अथ त्रिषष्ठितमोऽध्यायः। वैशम्पायन उवाच, अवजित्य धनञ्चापि विराटो वाहिनीपतिः, प्राविशन्नगरं हृष्टश्चतुर्भिः सह पाण्डवैः, चित्वा त्रिगर्तान् सङ्ग्रामे गाश्चैवादाय केवलाः। अशोभतमहाराजः सह पार्थश्रियावृतः, तमासनगतं वीरं सुहृदां प्रीतिवर्धनम्, उपतस्थोः प्रकृतयः समस्ता ब्राह्मणैः सह। सभाजितः ससैन्यस्तु प्रतिनन्द्याथ मत्सराट्, विसर्जयामास तदा द्विजांश्च प्रकृतिस्तथा। ततः स राजा मत्स्यानां विराटो वाहिनीपतिः, उत्तरं परिपप्रच्छ क्व यात इति चाब्रवीत्। आचक्षुस्तस्य संहृष्टास्त्रियः कन्याश्च वेश्मनि, अन्तःपुरचराश्चैव गुरुभिर्गोधनमृतं, विचेतुमभिसंरब्ध एक एवातिसाहसात्। बृहन्नलासहायश्च निर्यातः पृथिवीञ्जयः, उपयातानतिरथान् द्रोणं शान्तनवं कृपं, कर्णं दुर्योधनं चैव द्रोणपुत्रं च षड्रथान्। राजा विराटोऽथ वृषं प्रतप्तः श्रुत्वा सुतं ह्येकरथेन यातं बृहन्नलासारथिमाजिवर्धनम्। प्रोवाच सर्वान् अथ मन्त्रिमुख्यान्, सर्वथा कुरवस्ते हि ये चान्यवसुधाधिपाः। त्रिगर्तान् निर्जितान् श्रुत्वा न स्थास्यन्ति कदाचन, तस्माद् गच्छन्तु मे योधा बलेन महता वृताः। उत्तरस्य परीप्सार्थं ये त्रिगर्तैरवीक्षताः, हयांश्च नागांश्च रथांश्च शीघ्रं पदातिसङ्घांश्च ततः प्रवीरान्। प्रस्थापयामास सुतस्य हेतोर्विचित्रशस्त्राभरणोपपन्नम्। एवं स राजा मत्स्यानां विराटो अक्षोहिणीपतिः, व्याधिदेशाथ तां क्षिप्रं वाहिनीं चतुरङ्गिणीं। कुमारमाशु जानीत यदि जीवति वा न वा, यस्य यन्तागतः षण्ढो मन्येऽहन्न स जीवति। तमब्रवीद्धर्मराजः प्रहस्य विराटमार्तं कुरुभिः प्रतप्तं, बृहन्नलासारथिश्चेन्नरेन्द्र। परेण निष्यन्तितवाद्यगास्ताः, सर्वान्महीपान् सहितां कुरुंश्च। तथैव देवासुरयक्षनागान् अलं विजेतुं समरे सूतस्ते, स्वनुष्ठितः सारथिनाहितेन। अथोत्तरेण प्रहिता दूतास्ते शीघ्रगामिनः, विराटनगरं प्राप्य जयमावेदयंस्तदा। राज्ञस्ततः समाचख्यौ मन्त्री विजयमुत्तमं, पराजयं कुरुणाञ्चाप्युवायान्तं तथोत्तमम्।
मातरम् सर्वा विनिर्जिता गावः कुर्वश्च पराजिता उत्तरस्सह सूतेन कुशली च परन्तपः। कङ्क उवाच दृष्ट्या ते निर्जिता गावः कुरवश्च पराजिता दृष्ट्या ते जीवितः पुत्रः श्रूयते पार्थिवर्षभ नाद्भुतं त्वेव मन्येऽहं यत्ते पुत्र जयत्कुरून् ध्रुव एव जयस्तस्य यस्य यन्ता बृहन्नला। वैशम्पायन उवाच ततो विराटो नृपतिः सम्प्रहृष्टतनूरुहः श्रुत्वा तु विजयन्तस्य कुमारस्यामितौजसः आच्छादयित्वा दूतांस्तान् मन्त्रिणः सोऽभ्यचोदयत् राजमार्गः क्रियन्तां मे पताकाभिरलङ्कृताः पुष्पोपहारैररचन्तान् देवताश्चापि सर्वशः कुमारायोधमुख्याश्च गणिकाश्च स्वलङ्कृताः वादित्राणि च सर्वाणि प्रत्युद्यन्तु सुतं मम घण्टापणवकः शीघ्रं मत्तमारुह्य वारणं शृङ्गाटकेषु सर्वेषु आख्यातु विजयं मम उत्तरा च कुमारीभिर्भव्यीभिरभिसंवृता शृङ्गारवेषाभरण प्रत्युद्यातु बृहन्नलाम् श्रुत्वा तु तद्वचनं पार्थिवस्य सर्वे पुनः स्वस्तिकपाणयश्च भैर्यश्च तूर्याणि च वारिजश्च वेषैः परार्धैः प्रमदाशुभाश्च तथैव सूताः समागधैश्च नन्दीवाद्याः पणवास्तूर्यवाद्याः पुराद्विराटस्य महाबलस्य प्रत्युज्ययोः पुत्रमनन्तवीर्यम् प्रस्थाप्य सेनां कन्याश्च गणिकाश्च स्वलङ्कृताः मत्स्यराजो महाप्राज्ञः प्ररुष्ट इदमब्रवीत् अख्यानाहरसैरन्ध्रि कङ्कद्योतं प्रवर्ततां तन्तथा वादिनं दृष्ट्वा पाण्डवः प्रत्यभाषत न देवितव्यं हृष्टेन कितवेनेति न श्रुतं न त्वामद्य मुदा युक्तम् अहं देवितुमुत्सहे प्रियन्तु ते चिकीर्षामि वर्ततां यदि मन्यसे। विराट उवाच स्त्रियो गावो हिरण्यं हिरण्यञ्च यच्चान्यद्वसु किञ्चन न मे किञ्चित् त्वया रक्ष्यम् अन्तरेणापि देवितुं। कङ्क उवाच किन्तिद्यूतेन राजेन्द्र बहुदोषेण मानद देवे देवने बहवो दोषास्तस्मात्तत्परिवर्जयेत् श्रूयस्ते यदि वा दृष्टः पाण्डवो वै युधिष्ठिरः स्वराज्यं सुमहत्स्फीतं भ्रातृश्च त्रिदशोपमान् ज्यूते हारितवान् सर्वन् तस्माद्योतन्न रोचये।
अथवा मन्यसे राजन् दिव्या यदि रोचते। वैशंपायन उवाच प्रवर्तमाने द्योते तु मत्स्यः पाण्डवमब्रवीत् पश्य पुत्रेण मे युद्धे तादृशः कुरवो जितः। ततो ब्रवीन्मत्स्यराजन् धर्मपुत्रो युधिष्ठिरः बृहन्नलायस्य यन्ता कथं स न विजेष्यति। इत्युक्तः कुपितो राजा मत्स्यः पाण्डवमब्रवीत् समं पुत्रेण मे षण्ढं ब्रह्मबन्धो प्रशंससि। वाच्या वाच्यन्न जानीषे नूनं मामवमन्यसे। भीष्मद्रोणमुखान् सर्वान् कस्मात् न स विजेष्यति। वयस्यत्वात्तु ते ब्रह्मन् न पराधमिमं क्षमे। निदृशन्ते पुनर्वाच्यं यदि जीवितुमिच्छसि। युधिष्ठिर उवाच यत्र द्रोणस्तथा भीष्मो द्रौणिर्वैकर्तनः कृपः दुर्योधनश्च राजेन्द्र तथान्ये च महारथाः। मरुद्गणैः परिवृत्तः साक्षादपि शतक्रतुः कोऽन्यो बृहन्नलायास्तान् प्रतियुध्येत सङ्गतान्। विराट उवाच बहुशः प्रतिषिद्धोऽसि न च वाचन् नियच्छसि। नियता चेन्न विद्येत न कश्चिद्धर्ममाचरेत्। वैशंपायन उवाच ततः प्रकुपितो राजा तमक्षेणाह नद्भृशं। मुखे युधिष्ठिरं कोपात् नैवमित्येव भर्त्सयन्। बलवत्प्रतिविद्धस्य नस्तःशोणितमाश्गमत्। तदप्राप्तं महीं पार्थः पाणिभ्यां प्रत्यगृह्णत। अवैक्षत च धर्मात्मा द्रौपदीं पार्श्वतस्थिताम्। सा वेदतमभिप्रायं भर्तुश्चित्तवशानुगा। पूरयित्वा च सौवर्णं पात्रं कास्यमनिन्दिता। तच्छोणितं प्रत्यगृह्णात् यत्प्रसूस्रावपाण्डवात्। अथोत्तरशुभैर्गन्धैर्माल्यैश्च विविधैस्तथा। अवकीर्यमाणः संहृष्टो नगरं स्वैरमागमत्। सभाज्यमानः पौरैश्च स्त्रीभिर्जानपदैस्तथा। आसाद्यभवनद्वारं पित्रे सप्रत्यहारयत्। ततो द्वास्थः प्रविश्यैव विराटमिदमब्रवीत्। बृहन्नलासहायस्ते पुत्रो द्वार्युत्तरस्थितः। ततो रुष्टो मत्स्यराजः क्षत्तारमिदमब्रवीत्। प्रवेश्यतामुभौ तूर्णौन् दर्शनेऽप्सुरहं तयोः। क्षत्
तारं कुरु राजस्तु शनैः कर्ण उपाजयत् उपाजपत् उत्तरः प्रविशत्वेको न प्रवेश्या बृहन्नला एतस्य हि महाबाहो व्रतमेतत् समाहितं यो ममाङ्गे व्रणं कुर्यात् शोणितं वापि दर्शयेत् अन्यत्र सङ्ग्रामगतान् न सजीवेद संशयं न मृष्यात् भृश संक्रुद्धो मां दृष्ट्वैव स शोणितं विराटमिह सामात्यं हन्यात् सबलवाहनम् इति श्रीमहाभारते विराटपर्वणि त्रिषष्टितमोऽध्यायः।